श्रीमात्रे नमः अध्यायं कर्मयोगम् ॐ श्रीपरमात्मने नमः श्रीमद्भगवद्गीता अथ तृतीयोऽध्यायः अर्जुन उवाच ज्यायसि चेत्कर्मणस्ते मता बुद्धिर्जनार्दन तत्किं कर्मणि घोरे मान् नियोजयसि केशव व्यामिश्रेणेव वाक्येन बुद्धिं मोहयसी मे तदेकं वद निश्चित्य येन श्रीभगवानुवाच लोकेऽस्मिन् विविधानिष्ठा निष्ठा पुरा प्रोक्ता मया नघ ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनाम् न कर्मणामनारम्भान् नैष्कर्म्यं पुरुषोष्णुते न च संन्यसनादेव सिद्धिं समधिगच्छति न हि कश्चित् क्षणमपि जातु तिष्ठत्य कर्मकृत् कार्यते कर्म सर्वः प्रकृतिजैर्गुणैः कर्मेन्द्रियाणि संयम्य ययास्ते या मनसा स्मरन् इन्द्रियार्थान् विमूढात्मा मिथ्याचारस्स उच्यते यस्त्विन्द्रियाणि मनसा नियम्यारभतेऽर्जुन कर्मेन्द्रियः कर्मयोगम् असक्तः स विशिष्यते नियतं कुरु कर्मत्वं कर्म ज्ञायोह्यकर्मणः शरीरयात्रापि च ते न प्रसिद्ध्येदकर्मणः यज्ञार्थात् कर्मणोऽन्यत्र लोकोऽयं कर्मबन्धनः तदर्थं कर्म कौन्तेयमुक्तसङ्गः समाचर स यज्ञः प्रजा सृष्ट्वा पुरोवाच प्रजापतिः अनेन प्रसविष्यध्वम् एषवोत्विष्टकामधुक् देवान् तानेन ते देवा भावयन्तु वः परस्परं भावयन्तः श्रेयः परमवाप्स्यथ इष्टान् हि वो देवा दास्यन्ते यज्ञभाविताः तैर्दत्तानप्रदायिभ्यो यो भुङ्क्तेस्तेन एव सः यज्ञशिष्टाशिनः सन्तो मुच्यन्ते सर्वकिल्बिषैः भुञ्जते ते त्वघं पापा एपचन्त्यात्मकारणात् अन्नाद्भवन्ति भूतानि पर्जन्यादन्नसम्भवः यज्ञाद्भवति पर्जन्यो यज्ञः कर्म समुद्भवः कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षरसमुद्भवं तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम् एवं प्रवर्तितं चक्रन्नानुवर्तयति ह यः अघायुरिन्द्रियारामो मोघं स जीवति यस्त्वात्मरतिरेव आत्मतृप्तश्च मानवः आत्मन्येव च सन्तुष्टस्तस्य कार्यं न विद्यते नैव तस्य कृतेनार्थो न कृतेनेह कश्चन न चास्य सर्वभूतेषु कश्चिदर्थव्यपाश्रयः तस्मादसक्तः सततं कार्यं कर्म समाचर तोह्याचरस्कर्म परमाप्नोति पूरुषः कर्मणैव हि जनकादयः लोकसङ्ग्रहमेवापि सम्पश्यन्कर्तुमर्हसि यद्यदाचरति श्रेष्ठस्तत्तदेवेतरो जनः स कुरुते लोकस्तदनुवर्तते न मे पार्थास्ति कर्तव्यं त्रिषु लोकेषु किञ्चन नानवाप्तमवाप्तव्यं वर्त एव च कर्मणि यदि ह्यहन्न वर्तेयञ्जातुकर्मण्यतन्द्रितः मम वर्त्मानुवर्तन्ते मनुष्याः पार्थसर्वशः उत्सीदेयुरिमे लोका न कुर्यां कर्म चेदहं शङ्करस्य च कर्ता स्याम् उपहन्यामि मा प्रजाः सखः कर्मण्यविद्वांसो यथा कुर्वन्ति भारत कुर्याद्विद्वांस तथा सक्तश्चिगीर्षुल्लोकसङ्ग्रहं न बुद्धिभेदै जनयेत् अज्ञानां कर्मसङ्गिनां जोषयेत्सर्वकर्माणि सर्वकर्माणि युक्तः समाचरन् प्रकृतिः क्रियमाणानि गुणैः कर्माणि सर्वशः अहङ्कारविमूढात्मा कर्ताहमिति मन्यते तत्त्ववित्तु महाबाहो गुणकर्मविभागयोः गुणागुणेषु गुणेषु वर्तन्त इति मत्वा न सज्जते सज्जन्ते गुणकर्मसु तान् कृत्स्नविदो मन्दान् कृत्स्नविन्न विचालयेत् मयि सर्वाणि कर्माणि संयस्याध्यात्मचेतसा निराशी निर्ममोभूत्वा। भूत्वा युध्यस्वविगतज्वरः यये मतमिदं नित्यमनुतिष्ठन्ति मानवाः श्रद्धावन्तो न शूयन्तो मुच्यन्ते तेऽपि कर्मभिः ये त्वेतदभ्यसूयन्तो नानुतिष्ठन्ति मे मतं सर्वज्ञानविमूढांस्तान् विद्धिर्नष्टा न चेतसः दृशञ् चेष्टते स्वास्य प्रकृतिर्ज्ञानवानपि प्रकृतियान्ति भूतानि निग्रहः किं करिष्यति इन्द्रियस्येन्द्रियस्यार्थे रागत्वेषव्यवस्थितौ तयोनवशमागच्छेत् तौ ह्यस्य परिपन्थिनौ श्रेयान् स्वधर्मो विगुणः परधर्मात् स्वनुष्ठितात् स्वधर्मे निधनं श्रेयः परधर्मो भयावहः अर्जुन उवाच अथ केन प्रयुक्तोऽयं पापं चरति पुरुषः अनिच्छन्नपि वार्ष्णेय बलादिवनियोजितः श्रीभगवानुवाच काम एष क्रोध रजोगुणसमुद्भवः महाशनो महापाप्मा विद्धेनमिह वैरिणं धूमेनावृयते वह्निर्यथा धर्षो मलेन च यथोल्भ्येनावृतो गर्भस्तथा तेनेदमावृतम् आवृतञ्ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा कामरूपेण कौन्तेय दुष्पूरेण नलेन च इन्द्रिया स्यादिष्ठानमुच्यते एतैर्विमोहयत्येष ज्ञानमावृत्य देहिनम् तस्मात् त्वमिन्द्रियाण्यादौ नियम्यभरतर्षभ पाप्मानं प्रजहिह्येनै ज्ञानविज्ञाननाशनम् इन्द्रियाणि इन्द्रियेभ्यः परं मनः मनसस्तु परा बुद्धि यो बुद्धे परतस्तु सः एवं बुद्धे परं बुद्ध्वा संस्तभ्यात्मानमात्मना जहिशत्रुं महाबाहो कामरूपं दुरासदम् ॐ तत्सदिति श्रीमद्भगवद्गीतासु ब्रह्मविद्यायाय योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मयोगो नाम तृतीयोऽध्यायः ॐ श्रीकृष्णार्पणमस्तु हरे कृष्ण